पृथिवी शान्तिरन्तरिक्षगुं शान्तिर्द्यौ शान्तिर्दिशः शान्तिरवान्तरदिशा शान्तिरग्निः शान्तिर्वायुः शान्तिरादित्यः शान्तिश्चन्द्रमा शान्तिर्नक्षत्राणि शान्तिरापः शान्तिरोषधयः शान्तिर्वनस्पतयः शान्तिर्गौ शान्तिरजा शान्तिरश्वः शान्तिः पुरुषः शान्तिर्ब्रह्म शान्तिर्ब्राह्मणः शान्तिश्शान्तिरेव शान्तिः शान्तिर्मे अस्तु शान्तिः तया अगुं शान्त्या सर्वशान्त्या मह्यं द्विपदे चतुष्पदे च शान्तिं करोमि शान्तिर्मे अस्तु शान्तिः ये श्रेष्ठ ह्रेष्ठ गतिश्च तपो भेदा प्रतिष्ठा श्रद्धा सत्यं धर्मश्चैतानि मोत्तिष्ठन्तु मनोत्तिष्ठन्तु श्रेष्ठ ह्रेष्ठ गतिश्च तपो मेधा प्रतिष्ठा श्रद्धा सत्यं धर्मश्चैतानि भावाहारिषो उदायुषा स्वायुषो दोषदेनागुं रथेन पर्जन्यस्य सूक्ष्मेण दक्षाममुदागुं अनो तच्चक्षुर्देवहितं पुरस्तात् शुक्रमुच्चरते पश्येम शरदः शतं जीवेम शरदः शतं नन्दाम शरदः शतं मोदाम शरदः शतं भवाम शरदः शतगुं शृणवाम शरदः शतं प्रब्रवाम शरदः शतमजीदास्याम शरदः शतं योक्षसूर्यन्दृशे योदगान् महतो नवाद्विभ्राजमानः सलिलस्य मध्या समावृषभो लोहिताक्षः सूर्योऽपि पश्चिन्मनसा पुनातो ब्रह्मणश्चोदन्यसि ब्रह्मण आडे ब्रह्मण आवपनमतिदारिदेयं पृथिवी ब्रह्मणा महेदारितमेनेन महदन्तरिक्षं दिवन्दादार पृथिवी गुंसनेमा यदहन्वेद तदहन्धारयामि मामद्वेदोऽधि विश्वसते मेघामनीषेमा विशतागुं समेजे भूतस्य भव्यस्यावरुद्ध्यै सर्वमायुरयानि सर्वमायुरयानि आभिर्गेभिर्यदतो न ऊनमाप्यायय हरिवो वर्धमानः यदा सोत्रेभ्यो महि गोत्रादिभूयिष्ठभाजो मददे स्याम ब्रह्म प्रवादिष्मदन्नो महासेत् ॐ शान्ति शान्ति शान्तिः हासंयोरावृणीमहे गातुर्यज्ञाय गातुर्यज्ञपतये दैवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ